భగవత్పాదులు ప్రసాదించిన శ్రీలక్ష్మీనరసింహస్తోత్రినికేతన చక్రపాడే భోగీంద్ర భోగమనిరంజిత భవాబ్ధి భవాబ్ లక్ష్మీ నృసింహ మమే ब्रह्मेन्द्र रुद्रमरदर्क किोटिघटिताघ्रिकमलाकल कांति का लक्ष्मीलकुचुराज हंस लक्ष्मी नृसीम देवल संसार घोर गहने चरतो मुरारे रोग्रभीकर मृग प्रवरादित आर्द से निराग निपीडित लक्ष्मी नृसी मम देह संसारकूपमति घोरमगाधमूल दुखशत शर्म संसारगोपमतिघोरमगाधमूलम् सम्प्राव्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मीदृसिंह मम देहि नक्रग्रहक्रसननिग्रह विग्रहस्य व्यक्रस्य रागरसनोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहिकरावलम्बौ संसारवृक्षमगभीजमनन्दर्म आरुह्य दुःखबलितम् पदतो दयालो। लक्ष्मी नृसीह मेहरावलंब संसारसर्पघन वक्त भयोघ्रतीव्र तमस्त्रकालीन मूर्ते नागारिवाहन सुधा निवास शौरे लक्ष्मी नृसींह मेहरावलंब संसारदावदहनातुरभीकरोरु ज्वालावलीभिरतिदग्धतनोरुहस्य त्वत्पादपद्मसदसीम् शरणागतस्य लक्ष्मीनृसिंहमवदेहि करावलम्बौ संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशार्थ झशोपमस्य प्रोत्खण्डितप्रचुरताटकमस्तकस्य लक्ष्मीन्द्रसिंहममदेकरावलम्बौ संसार प्राणप्रयाण भव भीति समाकुलस्य लक्ष्मी नृसिंह मदे करावलंब अंधस्य मे हृत विवेक प्रभो बलिंद्रिय नाम धेय मोहांधकूपकुहरे लक्ष्मी नृसिंह नृसिंहममते करावलम्ब लक्ष्मीबदे कमलनाभसुरेश विष्णो वैकुण्ठ कृष्ण मधुसूदन पुष्कराक्ष ब्रह्मण्य जनार्दन वासुदेव देवेश देहि गुरुपनस्य करावलम्बं यन्मा ये योजितवभु प्रचुरप्रवाह मग्नार्थमत्र निवहो नुकरावलम्बं लक्ष्मीनुष्यं अजरणा अपजवधुरतेन स्तोत्रं कृतम् सुखकरम् भुवि शङ्करेण